स्थितः जीव इह स्थितः जीव इह स्थितः। ॐ आं ह्रीं क्रों यं रं लं वं सं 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 हंस सोऽहं शिवस्य सर्वेन्द्रियाणि वाक्मन्त्वचक्षु श्रोत घ्राण जिह्वा पाणि पादपायुपस्थानि इहागत्य सुखं तिरन्तु स्वाहा। दाहिने हाथ का अंगूठा शिवलिंग से स्पर्श करके 15 बार ओम का उच्चारण करेंगे। ओम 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 मनोजूदर्जुगतं सुप्रतिष्ठां वरदं मुखन्नं मावाहयामि स्थापयामि आसनार्थे बिल्वपत्रं निवेदयामि पाद्योरपाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे याचमनीयं समर्पयामि सर्वाङ्गेषु स्नायाम्। ॐ वरुणशिवं वरुणसदनमसि वरुणचरितसदन्यसि वरुणचरितसदनमसि वरुणचरितसदनमासीधा। हस्ते जलमादाय हस्ते वामहस्ते अक्षतानि गृहीत्वा ॐ वरुणं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्ष प्रजलताः स्त्रैरङ्गैस्तवाघुंसनो विवसेमहि देवहितं यदायुः। निर्वभद्रद्वारपालायै नमः। त्वा गणपतिगुं हवामहे प्रियाणं त्वा प्रियपतिगुं हवामहे निधीनं त्वा निधिपतिगुं हवामहे वसो मम आहमजानि कृपदमात्मजासि कृपदं मा। भूर्वस्वगं गणपतये नमः। ॐ मायङ्गोः वृषनिक्रमे सदन्मातरं पुरः पूर्वस्वम्बिकायै नमः। ॐ यदगन्धः प्रथमं जायमानोऽत्यन्तसमुद्रादुत वा पुरीघात सेन शवचा हरिणस्य बाहू ऋतुमन्मयिला तन्वे अरवन्न। ॐ भूर्वस्व षडाननायै नमः। ॐ मासुः भगवो न भीमो गणागणः शोभणसर्गणीनां सक्रन्दनो निमिषैकवीरः शतगुं सेना अजयसागमिन्द्रः। ॐ भूर्वस्व नन्दीश्वराय नमः। ॐ नमो सर्वेभ्यो देवेश पृथिवी मनोजे अन्तरिक्षे देवीदेभ्यः सर्वेभ्यो नमः। ॐ भूर्वस्व शिवाभूषणपन्नगायै नमः। ॐ विश्वयोन्यै नमः। महाविष्णवे नमः। कुबेराय नमः। ॐ नमः शम्भवाय च मयोभवाय च नमः। शङ्कराय च महेश्वराय च नमः। शिवाय च शिवतराय च। भूर्वस्व भगवते शाम्ब सदाशिवायै नमः। आसनार्थे बिल्वपत्रं निवेदयामि पाद्योर्पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे याचमनीयं समर्पयामि सर्वाङ्ग।